ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 20 पाठः गतपाठः सम्पन्नः। तस्मिन् 20 पाठे सर्वादौ फल्गुन्यषाढाभ्यां टानौ वक्तव्यौ इति इदं वार्तिकम् अस्माभिः पठितं। तत्र फल्गुनी अषाढः इति रूपद्वयम् अस्माभिः साधितमपि। ततश्च ततः अग्रे अस्माभिः शविष्ठाषाढाभ्यां झण् वक्तव्यः इति सूत्रम् इति वार्तिकान्तरं पठितं। सम्यक् तत्र शाविष्ठीयः आषाढीयः इति रूपद्वयं साधितं। ततः परं जयप्रोष्ठपदानाम् इति सूत्रं पठितम् अस्माभिः वृद्धिविधायकं। प्रोष्ठपदानाम् उत्तरपदस्य अचाम् आदेः अचः वृद्धिः स्यात् जातार्थे ङितिणितिकिति च इति तस्य अर्थः दृष्टः। प्रोष्ठपदासु जातः प्रोष्ठपादो माणवकः इति तस्य अर्थः च अस्माभिः दृष्टः। ततः परं तत्र नैव इति तु उदाहरणम्, अर्थः न उदाहरणम् इति दृष्टं। तत्रैव जे प्रोष्ठपदानाम् इत्यस्मिन् सूत्रे जे इत्यनेन जातार्थः भवति, अतः प्रोष्ठपदात्सु भवः इत्यत्र तु उत्तरपदादिवृद्धिः न भवति, प्रौष्ठपदः इत्येव भवति। ततः बहुवचननिर्देशात् पर्यायशब्दः अपि अत्र गृह्यते इति कृत्वा भद्रपादः इत्यपि रूपम् अस्माभिः साधितं। तदनन्तरं स्थानान्तगोशालखरशालाच्च इति सूत्रम् अस्माभिः पठितं। नाम सूत्रे परिगणितेभ्यः शब्देभ्यः जातार्थप्रत्ययस्य लुक् भवति इति तस्य अर्थः दृष्टः। अतः गोस्थाने जातः गोस्थानः, शाले जातः गोशालः, एवमेव खरशालः इति इमानि उदाहरणानि साधितानि। तत्र गोशालम् इति नपुंसकत्वे सति तस्य ह्रस्वत्वमपि भवति इति विभाषासेनासुराध्यायशालनिशानाम् इत्यस्यापि पठितस्य सूत्रस्य अत्र अस्माभिः स्मरणं कृतं। तदनन्तरं वत्सशालाभिदर्शयुक्षतभिषजो वा इति सूत्रम् अस्माभिः पठितं। नाम अस्मिन् सूत्रे पठितेभ्यः शब्देभ्यः जातार्थस्य लुग् विकल्पेन भवति, अतः वत्सशाले जातः वत्सशालः अपि भवति, वात्सशालः अपि भवति। अपि च तत्र वार्तिकम् एकं पठितं, जातार्थे प्रतिप्रसूतोऽण्वाडिद् वक्तव्यः इति। एवं खलु तत्र नाम पुनः प्रतिप्रसूतः भवति यः अणप्रत्ययः ठयं प्रबाध्य अण, नाम आदौ तत्र औत्सर्गिकम् अणं प्रबाध्य ठञ् प्राप्तः भवति, तन् ठयमपि प्रबाध्य अयम् अण यः पुनः परिप्रसूतो भवति सः डिद् वक्तव्यः इति एतेन वार्तिकेन उच्यते। अतः शातभिषजः, शातभिषः, शतभिषक् इति इमानि रूपाणि अस्माभिः क्रमशः तत्र पठितानि। ततः परं तत्र एवम् एतावान् विषयः एव अस्माभिः गते पाठे पठितः। एवञ्च अयम् आसीत् तत्र 20 पाठः। अधुना अग्रिमस्य पाठस्य आरम्भः भवति।
अग्रिमः पाठः भवति तत्र एकविंशः पाठः अस्माकं क्रमे। अतः एकविंशे पाठे अस्मिन् वयं इदानीम् अग्रिमं तत्र सूत्रं पठिष्यामः। तच्च अग्रिमं सूत्रं भवति एवं नक्षत्रेभ्यो बहुलम् इति। प्रकृतसूत्रे द्वे पदे स्तः, नक्षत्रेभ्यः इति एकं, बहुलम् इति च पदान्तरम्। नक्षत्रेभ्यः इति पञ्चमी विभक्तिः भवति इति जानीमः। बहुलम् इति तु प्रथमाविभक्तेः एकवचनान्तं भवति इत्यपि जानीमः। तत्र वयं पश्यन्तः स्मः यत् इतः प्राक्तनं सूत्रं तु शालाभिजितश्वयुक्छतभिषजो वा, सत्यं सत्यं। ततः अपि पूर्वं तत्र लुक् प्रकरणं प्रचलति खलु। शविष्ठा फल्गुन्यनुराधः स्वातितिष्य पुनर्वसु हस्तविशाखाषाढः बहुला लुक्, एवं खलु। तदनन्तरं सूत्रं पठितं स्थानान्तगोशालखर्शालाच्च, ततः परं वत्सशालाभिजितश्वयुक्छतभिषजो वा, तदनन्तरं नक्षत्रेभ्यो बहुलम् इति अधुना पठ्यमानं वर्तते। अतः लुक् प्रकरणे एव वयं स्मः। अतः शविष्ठा फल्गुन्यनुराधः इत्यादि सूत्रात् प्रकृतसूत्रं प्रति लुक् इत्यस्य अनुवर्तनं भवति। ततः प्रकृतसूत्रं प्रति तत्र जातः इति सूत्रम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे, एते सर्वे अपि अत्र लभ्यन्ते। समीचीनं। सूत्रार्थः द्रष्टव्यः। मूले किं कथयति अथवा व्याख्यातादौ किं कथयति। व्याख्याता तु उदाहरणे प्रविष्टः। सूत्रार्थं पश्यामः। तत्र इत्येव इति कथयति खलु मूले, नाम तद् अनुवर्तते इति। तत्र भवः तत्र जातः इति अनुवर्तते इति। तर्हि अग्रे कथयति, नैव तत्तु अहम् अग्रिमसूत्रं प्रति गतवान्। कृतलब्धक्रीतुकुशलाः नक्षत्रेभ्यो बहुलम् इत्यत्र पठनीयं मया, दोषः आचरितः, पुनः पठामि। नक्षत्रेभ्यो बहुलम् इत्यत्र सूत्रार्थं पश्यन्तु। जातार्थप्रत्ययस्य बहुलं लुक् स्यात् इति, नाम नक्षत्रेभ्यः। बहुलम् इत्यस्य च अर्थं वयं जानीमः एव। क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः इत्यादि कारिका अस्माकं परिचिता अस्ति एव। अतः नक्षत्रवाचकाः ये शब्दाः वर्तन्ते तेभ्यः यः जातार्थप्रत्ययः विधीयते तस्य बहुलं लुक् भवति इति अर्थः। समीचीनम्। इदानीम् उदाहरणं द्रष्टव्यं। तत्र भवन्तः उदाहरणं शक्नुवन्ति द्रष्टुं। मूले रोहिणः रौहिणः इति उदाहरणद्वयं प्रदत्तं वर्तते। तस्य विग्रहः व्याख्यात्रा उच्यमानः वर्तते। पश्यन्तु, रोहिण्यां जातः इत्यर्थः। नक्षत्राणो लुकि, नाम प्रकृते नक्षत्राण विधीयते। कः सः, केन सूत्रेण? सन्धिवेलाद्युतुनक्षत्रेभ्योऽण् इति सूत्रं खलु पूर्वं पठितं। तेन सूत्रेण तत्र जातः इत्यस्मिन् अर्थे प्रत्ययः विधीयते। कः? अण् इति प्रत्ययः विधीयते। तस्य अणः प्रकृतसूत्रेण लुक्। केन? नक्षत्रेभ्यो बहुलं। तदेव कथयति। नक्षत्राणो लुकि आदिवृद्धिनिवृत्तौ लुक् तद्धितलुकि इति स्त्रीप्रत्ययनिवृत्तिः। आदिवृद्धिः न भवति, अपि च लुक् तद्धितलुकि इत्यपि अस्माभिः सूत्रं पूर्वं पठितमेव प्रथमाध्यायस्थं। तद्धितलुकि सति उपसर्जनस्त्रीप्रत्ययस्य लुक् स्यात् इति तस्य अर्थः अस्माभिः दृष्टः एव, एवं खलु। अतः स्त्रीप्रत्ययस्यापि लुक् भवति। तर्हि किं तत्र लभ्यते? रोहिण इति शब्दः एव तत्र लभ्यते इति।
अग्रे कश्चन विशेषः उच्यमानः वर्तते। न च तथा सति तकारस्य नकारोऽपि निवर्तेत इति वाच्यम्। एवं खलु, केन प्रकृते ङीप् भवति, केन च तकारस्य नकारादेशः भवति रोहितशब्दे इति चेत् वर्णादनुदात्तात्तोपधात्तोनः इत्यनेन खलु। अतः तदेव उच्यते, न च तथा सति तकारस्य नकारोऽपि निवर्तेत इति वाच्यम्। नाम ङीप् निवृत्तश्चेत् तर्हि तत्सन्नियोगशिष्टः नकारोऽपि न स्यात्। एवं खलु उच्यते तस्य समाधानं। न हि रोहितशब्दोऽयं वर्णविशेषवाचकः। अयं वर्णविशेषवाचकः नास्ति, येन वर्णादनुदात्तात्तोपधात्तोनः इति ङीपो निवृत्तौ तकारोऽपि निवर्तेत। सम्यक् कथयति। किन्तु रोहिणीशब्दोऽयम् अव्युत्पन्नो नक्षत्रविशेषे रूढः। ओह् सम्यक्। तर्हि पूर्वं या ममापि अवधारणा आसीत् यत् रोहितशब्दात् तत्र प्रकृते ङीप् प्रत्ययः सम्पन्नः वर्तते, तथा नास्ति। तथा चेत् तर्हि तु निश्चयेन प्रकृते ङीपः निवृत्तौ सत्यां तत्र नकारस्यापि निवृत्तिः स्यात्। परन्तु अत्र रोहित इति तोपधः शब्दः एव नास्ति इति स्पष्टता क्रियमाणा अस्ति व्याख्यात्रा। भोः, अत्र रोहित इति तोपधः शब्दः एव नास्ति। अयं तु तदेव कथयति। किन्तु रोहिणीशब्दोऽयम् अव्युत्पन्नो नक्षत्रविशेषे रूढः। नाम नक्षत्रवाचकः अयं शब्दः, रोहिणी इति शब्दः अयम् अव्युत्पन्नः शब्दः, रूढ्या लब्धः, रूढः वर्तते। अयम् अत्र प्रकृतिप्रत्ययविभागः नास्ति। साक्षात् स्त्रियाम् इत्थमेव नक्षत्रविशेषार्थे अयं शब्दः उपयुज्यते इति। कुतः एवं कथयति? तदेव रोहिणी नक्षत्रे इति गौरादिपाठात् ङीष्। नाम प्रकृते गौरादिपाठात् ङीष् प्रत्ययः अत्र मन्तव्यः तत्र रोहिणी नक्षत्रे इत्यनेन सूत्रेण इत्यर्थः। एवं खलु। अतः प्रकृते एवं रीत्या व्यवस्था अवगन्तव्या। तदेव अग्रे कथयति। अतएव रोहिणी नक्षत्रं प्रजापतिर्देवता इत्यादौ अन्तोदात्तत्वं श्रूयमाणं न विरुध्यते इति। नाम अस्य विवरणस्य सम्बन्धः क्व अस्ति चेत् रोहितशब्दः यः अस्ति तस्मात् तु ङीप् प्रत्ययः अपि च तकारस्य नकारादेशः तदा एव भवितुम् अर्हति यदि सः रोहित इति शब्दः तत्र वर्णानां तणत्तिनितान्तानाम् इति फिट्सूत्रेण आद्युदात्तत्वम् अन्तोदात्तत्वम् आद्युदात्तत्वम् अन्तानुदात्तत्वं च अन्ते अनुदात्तत्वं च भजते। तदा एव यतः वर्णादनुदात्तात्तोपधातुना यतः अनुदात्तात् इत्युक्तं तत्र। अतः परन्तु रोहिणी नक्षत्रं प्रजापतिर्देवता इति कस्मिंश्चित् प्रयोगे अन्तोदात्तत्वं श्रूयमाणं न विरुध्ये। नाम तस्य अन्तोदात्तत्वं भवति। तच्च अन्तोदात्तत्वम् अस्माभिः तदा एव शक्यते स्वीकर्तुं यदा तत्र रोहिणी इति शब्दः रूढः गृहीष्यते। तत्र गौरादिपाठत्वात् ङीष् प्रत्ययः च अस्माभिः स्वीकरिष्यते। यतः वर्णादनुदात्तात्तोपधात्तोनः इत्यनेन सूत्रेण यदि तत्र अस्माभिः ङीप् प्रत्ययः नकारादेशश्च तकारस्य विधेयः तर्हि तस्य शब्दस्य सुतराम् अन्तोदात्तत्वं न भवति, तस्य अन्तानुदात्तत्वमेव भवति। सम्यक्। अयञ्च विषयः अस्माभिः पूर्वं तत्र वर्णादनुदात्तात्तोपधात्तोनः इति सूत्रपठनवेलायां वा अथवा शब्दाधिकारस्य आरम्भे एव तत्र ञाप्रातिपदिकात् इत्यत्र ञापोः ग्रहणसमये वा लोहितिका लोहिनिका इति रूपसाधनसमये वा मुहुः श्रुतः वर्तते। नूतनः अयं विषयः नास्ति। अतः मन्ये एषा पङ्क्तिः तथा क्लेशाय न स्यात्।
समीचीनम्। अतः तत्र विद्यमानम् अन्तोदात्तत्वमपि न विरुध्यते, नाम तत्र सङ्गतिः भवति। अन्यथा वर्णादनुदात्तातोपधात्तो नाम अहं तदेव अग्रे कथयन् अस्ति। अन्यथा वर्णानां तणतिनितान्तानाम् इति आद्युदात्तत्वं स्यात् इत्यलं। नाम तेन सूत्रेण प्रकृते आद्युदात्तत्वं स्यात् इति। एवं खलु। इति किञ्चन विवरणं मूले अनुक्तमपि अत्र विहितं, यद्यपि एतावन्तः विचाराः मूले नोक्ताः वर्तन्ते। परन्तु अत्र एका जिज्ञासा जायते। वर्णा नाम अन्तोदात्तत्वं रोहितशब्दस्य भवति खलु? आं सत्यं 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 सत्यं। नाम रोहितशब्दस्य वर्णानां तणतिनितान्तानाम् इत्यनेन शब्देन तान्तत्वात् आद्युदात्तत्वं विधीयते। तर्हि अनुदात्तं पदमेकवर्जमिति अन्ये अनुदात्ताः भवन्ति। आम्, नक्षत्रवाचकः यः रोहिणी इति शब्दः तस्य तु अन्तोदात्तत्वमेव उपेक्षितं, तस्मिन् उदात्तत्वं नापेक्षितम् इति एषः प्रतिपादयन् अस्ति। यदि रोहितशब्दः अत्र स्वीकृतः वर्णादनुदात्तातोपधात्तोनः इत्यनेन च नीप्नत्वे विहिते, तर्हि तु प्रकृते अन्तोदात्तत्वं न स्यात् इति। रोहिणीशब्दस्य अपि तु आद्युदात्तत्वं स्यात्। आद्युदात्तत्वं च नापेक्षितम्, अन्तोदात्तत्वमेव अपेक्षितम्। आम्, अधुना स्पष्टं भवतु। एवं तर्हि एतावान् विषयः अत्र चर्चितः। अत्र तर्हि प्रकृते एतावता तु अस्माभिः रोहिणः इति एकमेव रूपं खलु साधितं। पक्षे अन्यदपि रूपं खलु साधितं वर्तते, किं रौहिणः इति वा न वा? तर्हि तत्र नाम जातार्थप्रत्ययस्य बहुलं लुक् स्यात् इति खलु उक्तं। तर्हि बहुलम् इत्यत्र विकल्पोऽपि एकः अर्थः भवति। अतः बहुलग्रहणसामर्थ्यात् यस्मिन् पक्षे लुक् न भवति तस्मिन् पक्षे, नाम तस्य अणः लुक् यस्मिन् पक्षे न भवति, नक्षत्राणः लुक् यस्मिन् पक्षे न भवति, तत्र तु आदिवृद्धिः श्रूयते एव। अतः अपि च रौहिणी अ इत्यवस्थायाम् ईकारस्य यस्य चैतन्येन लोपः, रौहिण रौहिण सुप्रत्ययः सस्य ऋत्वविसर्गे सति रौहिणः इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः इति प्रायः बहुलग्रहणसामर्थ्यात् इत्येव अहं चिन्तयामि। अत एव प्रकृते बहुलग्रहणं कृतं किल, अन्यथा बहुलग्रहणस्य प्रयोजनं किं स्यात् इत्यपि द्रष्टव्यं खलु। नक्षत्रेभ्यो बहुलम् इति भवतु नाम। ततः अग्रे इदानीं सूत्रम् अस्माभिः पठनीयं वर्तते। कृतलब्धक्रीतकुशलाः इति प्रकृते कृतलब्धक्रीतकुशलाः इति प्रथमाविभक्तेः बहुवचनान्तं रूपं भवति। समीचीनम्। कृतश्च लब्धश्च क्रीतश्च कुशलश्च कृतलब्धक्रीतकुशलाः इति अत्र इतरेतरयोगद्वन्द्वे इदं पदं ज्ञेयम्। तत्र जातः इत्यस्मात् सूत्रात् तत्र इति अनुवर्तते। अतः एव मूले कथयति खलु तत्र इत्येव। तदेव व्याख्यात्रा तत्र कथयन्नस्ति। तत्र इत्येव, तत्र जातः इत्यतः तत्र इत्येव अनुवर्तते इति। जात इति तु निवृत्तम् इत्यर्थः, नाम जातः इति तु प्रकृते न अनुवर्तते इति। अतः एव विशेषेण उक्तवान् तत्र इत्येव, नाम तत्र जातः इत्यस्मात् तत्र इत्येव अनुवर्तते इति, न तु जातः इति। तर्हि
इतः अन्ये अर्थाः आरब्धाः खलु, क्रीतः लब्धः क्रीतः कुशलः, कृतः लब्धः क्रीतः कुशलः। अतः तत्र इति तेन तैः अर्थैः सह योजनीयः। तत्र कृतः, तत्र लब्धः, तत्र क्रीतः, तत्र कुशलः, एवं रीत्या तत्र अर्थाः अस्माभिः संसाध्याः। एवं खलु। तर्हि मूले सूत्रार्थः उक्तो वा नैव, साक्षात् उदाहरणमेव दत्तं। व्याख्याता सूत्रार्थं कथयन्नस्ति, तत्र पश्यन्तु। तथा च कृतो लब्धः क्रीतः कुशलो वा इत्यर्थे सप्तम्यन्तात् अणादयः घादयश्च यथा यथं स्युः इत्यर्थः इति। अणादयः नाम अण इति उत्सर्गः खलु विहितः। औत्सर्गिकाः ये अणादयः सन्ति ते घादयश्च विशिष्टाभ्यः परिगणिताभ्यः प्रकृतिभ्यः घादयः ये उक्ताः किल, राष्ट्रावारभारात् घघं, ते यथा यथं नाम यथा यथा तेषां विधानम् अथवा प्राप्तिः भवति ते तथा तथा भवेयुः इति। एवं खलु। ततः अयं सूत्रार्थः सप्तम्यर्थात् प्रातिपदिकात् कृतः लब्धः क्रीतः कुशलः एषु चतुर्षु अर्थेषु यथा विहितं प्रत्ययो भवति इति। तद् अग्रे उदाहरणेषु इतोपि विषयः स्पष्टः भविष्यति। सृग्न इति मूले पश्यन्तु। सृग्ने कृतः लब्धः क्रीतः कुशलः वा पश्यन्तु, एकेनैव वाक्येन सृग्नः इति उदाहरणं प्रस्तुतं। सृग्नः नाम देशविशेषः, स्थानविशेषः। तत्र अर्थात् सृग्ने कृतः, यः कोऽपि कृतः, पाठो वा वृक्षः वा अथवा किमपि कार्यविशेषो वा, लब्धः तत्र यः लब्धः, सृग्ने यः क्रीतः, सुग्ने यः कुशलः, सः सृग्नः भवति इति अत्र अर्थः वर्तते। अतः प्रकृते तदेव कृतलब्धः क्रीतकुशलाः इत्यनेन सूत्रेण अण इति प्रत्ययः भवति। विशेषेण प्रत्ययनिर्देशाभावात् औत्सर्गिकः अण प्राग्दीव्यतोण स एव अण प्रकृते एतेन सूत्रेण विधीयते। अतः सृग्न अण आदिवृद्धिः, सृग्न भत्वात् अकारलोपः, सृग्न सृग्न सुप्रत्ययः सस्य रुत्वविसर्गे सति सृग्नः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः अग्रे किं कथयति व्याख्याता, तदेव औत्सर्गिकोण तदुक्तमेव। अग्रे उक्तं राष्ट्रे कृतः राष्ट्रियः इत्याद्यप्युदाहार्यं। तदेव राष्ट्रे कृतः, राष्ट्रे लब्धः, राष्ट्रे क्रीतः, राष्ट्रे कुशलः, एतावत्सु अर्थेषु राष्ट्रियः इति रूपं भवितुम् अर्हति। सम्यक्। एवमेव अन्येपि ये पूर्वं शब्दाः तेभ्यश्च प्रत्ययाः उक्ताः, तेषु अपि एषा व्यवस्था अस्माभिः ज्ञातव्या। समीचीनम्। अग्रे इदानीं सूत्रं तत्र वर्तते, प्रायभवः इति। प्रायभवः इत्यस्मिन् सूत्रे एकमेव पदं भवति। प्रायणभवः प्रायभवः, प्रथमान्तं प्रथमाविभक्तेः एकवचनं तद् भवति। प्रकृते तत्र जातः इत्यस्मात् सूत्रात् तत्र इत्यनुवर्तते। तदेव कथयति खलु मूले, तत्र इत्येव। ततः तत्र मूले तु उदाहरणं दत्तं, सूत्रार्थः अस्माभिः ज्ञेयः स्यात्। अन्यदपि अत्र अनुवर्तते बहु किमपि, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतोण समर्थानां प्रथमाद्वा शेषे इत्यादिकम्। ततः सूत्रार्थः व्याख्यात्रा उच्यमानः अस्ति। पश्यन्तु,
प्रायभवः इत्यर्थे सप्तम्यन्तात् अणादयः घादयश्च यथा यथं स्युः इत्यर्थः। नाम अणादयः प्रत्ययाः घादयश्च प्रत्ययाः यथा यथं भवन्ति इति, नाम यथा योग्यं भवन्ति इति। सम्यक्। अग्रे कथयति प्रायशब्दस्य व्याख्यानम् इति। तदेव मूले उक्तं खलु उदाहरणकथनवेलायां सृग्णे प्रायेण अर्थात् बाहुल्येन, प्रायशब्दस्य को अर्थः बाहुल्यम् इत्यर्थः। प्रायेण अर्थात् बाहुल्येन भवति स्रौघ्नः इति। अतः तदेव अग्रे कथयति तत्र भव इत्येव सिद्धत्वात् प्रत्याख्यातमिदं भाष्ये इति। तत्र भवः इत्यनेन एव अयमपि अर्थः लब्धः भवति इति कृत्वा अस्य सूत्रस्य अपेक्षा नास्ति इति भाष्ये उच्यते। सम्यक्। एतावानेव विशेषः अस्मिन् सूत्रे भवति, नान्यत् किमपि। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रम् अस्ति एवम् उपजानूपकर्णोपनिवेष्टक् इति। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। उपजानूपकर्णोपनिवेः इति एकं पदं सूत्रे वर्तते। उपजानूपकर्णोपनीवि इति इकारन्तस्य शब्दस्य पञ्चमीविभक्तेः एकवचनान्तम् इदं पदं भवति। सम्यक्। यद्यपि अत्र समाहारद्वन्द्वः वर्तते। कथं विग्रहः? उपजानू च उपकरणञ्च उपनीवि च। तत्र उपजानूपकर्णोपनिवि एवं खलु समाहारे वस्तुतः नपुंसकेन भाव्यं, परन्तु प्रकृतिपुंस्त्वं श्रूयमाणं वर्तते। अतः समाहारे सत्यपि अत्र उपजानूपकर्णोपनिवि इति न वक्तव्यं, परन्तु उपजानूपकर्णोपनिविः इति वक्तव्यं। यथा ऊकालोज्झ्रस्वदीर्घप्लुतः ह्रस्वदीर्घप्लुतः इति उच्यते। तद्वदेव साक्षात्। अन्यथा नाम कुतः अत्र पुंस्त्वं वर्तते समाहारेऽपि? अन्यथा उपजानूपकर्णोपनीवेः इति न वदेत् सूत्रकारः। यथा वारिशब्दस्य पञ्चमी एकवचने वारिणः इति भवति खलु, तद्वत् उपजानूपकर्णोपनीविनः इति वदेत्, नपुंसकलिङ्गे वदेत्, परन्तु तथा न उक्तवान्। सः तु पुल्लिङ्गे उक्तवान्। अतः समाहारेऽपि अत्र पुल्लिङ्गत्वं सौत्रत्वात् समाधेयं, सौत्रत्वात् तस्य साधुत्वं वक्तव्यम् इति। एवं खलु। ततः तत्र सर्वत्र अव्ययीभावसमासः अस्ति। एतेषु अन्तः अपि करणस्य समीपं जानुनः समीपम् उपजानु अव्ययीभावः वर्तते, अव्ययं विभक्तिसमीपसंवृत्ति। करणस्य समीपम् उपकरणं, नीवेः समीपम् उपनीवि एवं खलु। परन्तु समासे समासगतपुंस्त्वं तु अत्र सौत्रत्वादेव साध्यम् इति। समीचीनं। तर्हि प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यम्। नाम प्रायभवः इति यः अर्थः वर्तते सः अर्थः अत्र अनुवर्तते। तत्र जातः इत्यस्मात् तत्र इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतोण् समर्थानां प्रथमाद्वा शेषे इति सर्वमपि अत्र लभ्यते। समीचीनम्। अतः सूत्रार्थः द्रष्टव्यः। मूले तु सूत्रार्थः नोक्तः, व्याख्यात्र किमुच्यते तत् पश्यामः। प्रायभवः इत्यर्थे नाम यः अर्थः अस्माभिः गतसूत्रे पठितः तस्मिन् अर्थे
उपजानु उपकर्ण उपनीवि इति एभ्यः नाम एतेभ्यः शब्देभ्यः ठगित्यर्थः नाम ठक् इति प्रत्ययः भवति इत्यर्थः। सम्यक् अग्रे कथयति व्याख्याता। उपजान्वादिषु सामीप्ये अव्ययीभावः अव्यं विभक्तिसमीपसमृद्धि समीप नाम सामीप्ये अव्ययीभावः अत्र वर्तते। स च अव्ययीभावः अस्माभिः पूर्वं पठित एवं खलु। अस्तु, तर्हि इदानीं क्रमशः त्रयः शब्दाः पठिताः, अतः त्रयाणामपि उदाहरणानि अस्माभिः अत्र पठनीयानि वर्तन्ते। औपजानुकः इति तत्र प्रथमम् उदाहरणमिदं भवति। तत्र व्याख्यात्र उच्यते जानुनः समीपम् उपजानु इति पूर्वम् अस्माभिः विग्रहः प्रदर्शितः एव। तत्र प्रायभवः इत्यर्थः इति वदति व्याख्याता। अर्थात् उपजानुप्रायभवः तत्र नाम क्व उपजानु इति, यतः तत्र अव्ययीभावसमासः अस्ति, अतः अव्ययीभावसमासे सप्तमी विभक्तेः एकवचने उपजानु इति खलु भवति, तद् अव्ययमेव। अतः तत्र प्रायभवः इत्यस्मिन् अर्थे तत्र रूपं साधनीयम् अस्ति अस्माभिः। औपजानुकः इति खलु। तर्हि उपजानूपकरणोपनिवेष्ठक् इत्यनेन सूत्रेण तत्र ठक् इति प्रत्ययः कर्तव्यः। का स्थितिः जायते? उपजानु ठ, ततः प्रकृते ठस्येकः इत्यनेन सूत्रेण ठ इत्यस्य स्थाने इकादेशस्य प्राप्तिः भवति, परन्तु तत्प्रपाद्य अस्माभिः पूर्वं सूत्रं पठितमासीत् इसुसुक्तान्तात् कः इति। तेन सूत्रेण ठ स्थाने क इति आदेशो भवति। अतः उपजानु क इति आयाति। उपजानु क इत्यवस्थायाम् अयं यः अत्र प्रत्ययः विहितः सः ठक् खलु, सः कित्, अतः कित् चैत्यनेन आदिवृद्धिः अपि खलु कर्तव्या। अतः औपजानुका इति लभ्यते। ततः सुप्रत्ययः सस्यरुत्वविसर्गे सति औपजानुकः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। अपरः शब्दः, द्वितीयः शब्दः कः पठितः सूत्रे इति चेत् उपकरणम् इति खलु। तस्य विषये अग्रे वक्तव्यं, परन्तु व्याख्यात्रा पूर्वं किमुक्तं? तत्र प्रायभवः इत्यर्थः इति तु अस्माभिः दृष्टमेव। सम्यक्। ततः परं कथयति औपकरणिक इति। तदेव नाम उपकरणम् इति शब्दः खलु अग्रे। अतः कथं विग्रहः तदेव कथयति अग्रे। करणस्य समीपम् उपकरणम् इति पूर्वमुक्तमेव। तत्र प्रायभवः अथवा उपकरणं प्रायभवः एवं रीत्या वा विग्रहः अत्र प्रदर्शयितुं शक्यते। अत्रापि उपकरण ङि इति सप्तम्यन्तात् उपजानूपकरणोपनिवेष्ठक् इत्यनेन सूत्रेण ठक् प्रत्ययः, ततः ठस्येकः इत्यनेन तस्य इकादेशः उपकरण इक, किति च इत्यनेन आदिवृद्धिः औपकर्ण इक, यस्येति च इत्यनेन अकारलोपः औपकर्ण इक औपकर्णिक, सुप्रत्ययः सस्यरुत्वविसर्गे सति औपकर्णिकः इति रूपं सिद्धं भवति। सम्यक्। ततः तृतीयः शब्दः सूत्रे पठितः अस्माभिः उपनीवि एवं खलु। तत्र कथयति व्याख्याता नीवेः समीपम् उपनीवि एवं खलु। तत्र प्रायभवः इत्यर्थः इति विग्रहं कथयति। एवमपि विग्रहः वक्तुं शक्यते उपनीवि प्रायभवः। यथा उपनीवि इत्यत्र अव्ययीभावसमासः अस्ति खलु, अतः उपनीवि प्रायभवः इति। ततः उपनीवि ङि इति सप्तम्यन्तात् उपजानूपकरणोपनिवेष्ठक् इत्यनेन सूत्रेण ठक् प्रत्ययः भवति।
प्रातिपदिकसंज्ञा ततः सुपः लुकि सति ठस्य एकः इत्यनेन इकादेशे सति किति च इत्यनेन आदिवृद्ध्यौ वृद्धौ सत्याम् औपनिवि औपनीवि इका इति स्थितिः भवति। तदनन्तरं यस्य इति च इत्यनेन इकारस्य लोपे सति औपनीविक सुप्रत्ययः सस्य रुत्ते विसर्गे सति औपनीविकः इति रूपं तत्र सिद्धं भवति इति। इत्येवं क्रमेण अस्माभिः त्रीणि उदाहरणानि अत्र चर्चितानि। सम्यक् पश्यतः, प्रकृतेः उदाहरणत्रयस्य अस्माभिः अर्थः अपि ज्ञेयः, अथवा वयं कथं तस्य प्रयोगं कर्तुं शक्नुमः इत्यपि द्रष्टव्यम्। सम्यक् तत्र उपजानुप्रायभवः यः भवति सः औपजानुकः भवति, अर्थात् जानुनोः समीपे एव यः भवति सः औपजानुकः, सः यः कोऽपि भवितुमर्हति। जानुनोः समीपे विद्यमानः मांसखण्डविशेषो वा, अथवा तत्र विद्यमानः केशविशेषो वा, अथवा भिन्नं किमपि वस्तु। एवमेव कर्णस्य समीपं यद्भवति अथवा नीवेः समीपं यद्भवति। नीविशब्दस्य अर्थार्थं तत्र कोशः द्रष्टव्यः, तस्य बहवः अर्थाः भवन्ति। कटिभागे बध्यमानसूत्रविशेषोऽपि नीविपदवाच्यः भवति। अपि च भिन्नपरिमाणार्थे परिमाणाय प्रयुज्यमानः पात्रविशेषोऽपि कोशे नीवि शब्दस्य अर्थत्वेन तत्र उदाहृतः दृश्यते। भवतु नाम। एवञ्च इमानि तत्र उदाहरणानि सम्भवन्ति अस्य सूत्रस्य। एतावानेव च विशेषः उपजानोपकरणोपनिवेष्टक इति सूत्रगतः भवति। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं च सूत्रं भवति सम्भूते इति। सम्भूते इति सूत्रे एकमेव पदं भवति। सप्तमीविभक्तेः एकवचनान्तम् इदं पदं भवति। तत्र जातः इत्यस्मात् सूत्रात् तत्र इत्यनुवर्तते। अतः व्याख्याता कथयति पश्यन्तु, तत्रेत्येव, अर्थात् तत्र इति एव अत्र अनुवर्तते, तत्र जातः इति समग्रं सूत्रं तु नानुवर्तते इति। समीचीनं। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दिव्यतोण् समर्थानां प्रथमाद्वा शेषे इति सर्वमपि अत्र लभ्यते। सम्यक्। ततः अग्रे कथयति, सूत्रार्थं कथयति व्याख्याता। पश्यन्तु, सप्तम्यन्तात् सम्भूते अर्थे, नाम सप्तम्यन्तं प्रातिपदिकम् अत्र अपेक्षितं। तस्मात् सम्भूते अर्थे अणादयः घादयः च यथायथं स्युः, नाम यथा यस्याः प्रकृतेः अणादयो वा घादयो वा प्राप्ताः भवन्ति ते भवेयुः इत्यर्थः इति सूत्रस्य अर्थो भवति। सम्यक्। सम्भूतशब्दस्य अर्थं कथयति व्याख्याता। सम्भवः सम्भावना इति। एवं खलु। सम्भवः सम्भावना इति भवति। अतः प्रकृते उदाह्रियते। मूले पश्यन्तु भवन्तः, सृघ्ने सम्भवति स्रौघ्नः, अथवा सृघ्ने सम्भूतः स्रौघ्नः इति विग्रहः कर्तुं शक्यः। अतः प्रकृते सृघ्न इत्यस्मात् शब्दात् सम्भवति इत्यस्मिन् अर्थे तत्र सम्भूते इत्यनेन औत्सर्गिकः अण भवति। एवं खलु। अतः
स्रौघ्न सृघ्न अण स्रौघ्न अलोपः स्रौघ्न स्रौघ्न सुप्रत्ययः सस्य ऋत्विसर्गे सति स्रौघ्नः इति रूपं तत्र सिद्धं भवति। सम्यक्। एवमेव अन्ये यथा राष्ट्रावारवारात् खखौ राष्ट्रशब्दात् सम्भूते अर्थे घप्रत्ययः अपि वक्तुं शक्यते। राष्ट्रे सम्भवति अथवा राष्ट्रे सम्भूतः राष्ट्रियः एवं रीत्या अपि तत्र विग्रहः वक्तुं शक्यः। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति एवं कोशाढ्ढञ् इति। तत्र कोशात् इति पञ्चमी विभक्तेः एकवचनं भवति। ढञ् इति प्रथमा विभक्तेः एकवचनं भवति। तत्र जातः इत्यस्मात् सूत्रात् तत्र इत्यनुवर्तते। सम्भूते इत्यपि अनुवर्तते गतसूत्रं। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे ये तत्सर्वमपि प्रकृते लभ्यते। ततः सूत्रार्थः कर्तव्यः। मूले साक्षात् उदाहरणमेव प्रदत्तं, कुतः अर्थे तथा महान् विशेषो नास्ति इति कारणात्। तर्हि तत्र सूत्रार्थः नाम कोश इति शब्दात् कीदृशात् सप्तम्यन्तात् सम्भूते इत्यस्मिन् अर्थे ढञ् इति प्रत्ययः भवति शेषः अथवा शैषिकः। तर्हि तत्र उदाह्रियते मूले किं पश्यन्तु, कौशेयं वस्त्रम् इति। तत्र कौशेयं वस्त्रं प्रकृते कोशे सम्भूतम् एवं रीत्या विग्रहः उच्यते। तत्र कोश इति सप्तम्यन्तात् सम्भूते इत्यस्मिन् अर्थे अण् आदौ प्राप्तः भवति। सम्भूते इत्यनेन औत्सर्गिकः अण्, परन्तु प्रकृतसूत्रेण कोशशब्दात् ढञ् प्रत्ययः विधीयते सम्भूते इत्यस्मिन् अर्थे। तर्हि कोश ढञ् एयादेशः आदिवृद्धिः, कौश एया शकारोत्तरवर्तिनः अकारस्य लोपः, कौशेय सुप्रत्ययः सस्य ऋत्विसर्गे सति कौशेयः इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः अग्रे व्याख्याता किं कथयति तत् पश्यन्तु। नाम किम् अस्य उदाहरणस्य अर्थः कः? कथयति कृमिविशेषकोशस्य विकारः इत्यर्थः। कृमिविशेषः वर्तते, तस्य कोशस्य विकारः भवति। नाम सः कश्चन कृमिविशेषो भवति, सः तन्तोः निर्माणं करोति, एवं खलु। तेन तन्तुना एव पटः निर्मीयते तत्र यन्त्रालये। पुरा हस्तैः निर्मीयते स्म पटः, अधुना यन्त्रालये तत् बृहत् परिमाणे साध्यते। यद्यपि अधुना वस्त्रनिर्माणपरिपाटी सा नास्ति, अधुना तु यान्त्रिकं सर्वं वर्तते। तद् वस्त्रं कथं केन निर्मीयते, के तत्र धातवः उपयुज्यन्ते इत्यपि वयं न जानीमः। परन्तु तथापि वस्त्रस्य मूलतः स्रोतः यद् वर्तते, तत् स्रोतः सः कृमिविशेषः एव भवति इति।
अतः तस्य विकारः इत्यस्मिन् अर्थे नाम अयम् अर्थः प्रकृतिः नाम विकारार्थः अत्र नाम कोशे भवः नाम कौशेयं वस्त्रं नाम तदेव कृमिविशेषकोशस्य विकारः नाम कृमिविशेषः एकः भवति कीटविशेषः तस्य कोशः भवति एकः सः तस्य वस्त्रस्य निर्माणं करोति तस्यैव विकारः भवति तद्वस्त्रत्वेन यल्लभ्यते कथमयमर्थः अत्र गृहीतः इति चेत् तत्र कथयति अग्रे विकारे कोशाढ्ढञ् इति वार्तिकात् नाम इदं वार्तिकं दृश्यते भाष्ये अतः तद्वार्तिकं पुरस्कृत्य वास्तविकः अयम् अर्थः अत्र ग्राह्यः यद्यपि मूलेनोक्तं परन्तु व्याख्यात्रा अयं विषयः स्पष्टीक्रियमाणः वर्तते विस्ताराय तु भाष्यम् उद्घाट्य द्रष्टव्यं क्व इदं वार्तिकं पठितमिति भवतु एतावान् विशेषः एतत् सूत्रगतः भवति तदधुना वयम् अग्रिमं सूत्रं प्रविशामः अग्रिमं सूत्रं भवति एवं कालात् साधु पुष्प्यत्पच्यमानेषु इति तत्र प्रकृतसूत्रे द्वे पदे भवतः कालात् इति एकं पदं पञ्चमे विभक्तेः एकवचनान्तं भवति काल इति शब्दस्य द्वितीयं पदं भवति पुष्प्यत्पच्यमानेषु इति नैव साधु पुष्प्यत्पच्यमानेषु इति भवति द्वितीयं पदं सम्यक् अस्य विग्रहः ज्ञेयः कथमस्य विग्रहः इति चेत् साधुश्च पुष्प्यत् च पच्यमानश्च साधुपुष्प्यत्पच्यमानाः तेषु साधुपुष्प्यत्पच्यमानेषु सम्यक् इतरेतरयोगद्वन्द्वः प्रकृते भवति तत्र जातः इत्यस्मात् सूत्रात् तत्र इत्यनुवर्तते ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इत्यादिकं सर्वम् अत्र लभ्यते ततः सूत्रार्थः अस्माभिः अत्र ज्ञेयः व्याख्याता किं कथयति तत्र इत्येव नाम तस्य अनुवर्तनं भवति अत्र तत्र जातः इत्यस्मात् तत्र कथयति सूत्रार्थं किं साधुः पुष्प्यत् पच्यमानम् इत्यर्थेषु नाम एते अत्र त्रयः अर्थाः परिगणिताः वर्तन्ते इत्यर्थेषु सप्तम्यन्तात् नाम प्रातिपदिकं कीदृशमपेक्षितं सप्तम्यन्तं यथाविहितं प्रत्ययाः स्युः इत्यर्थः अर्थात् आहत्य अर्थः सम्भवति अत्र तत्र साधुः तत्र पुष्प्यत् तत्र पच्यमानं यथा तत्र इत्यपि अनुवर्तते खलु अतः एवं किल एवमत्र अर्थः ज्ञेयः नाम अर्थः ज्ञेयः अग्रे कथयति पुष्प्यत् इति पदविषये कथयति पुष्पविकसने इति दैवादिकाल्लटः नाम दैवादिकात् लटः शतरि नाम लट् प्रत्ययस्य स्थाने शत्रुप्रत्यये सति पुष्प्यत् इति भवति नाम एतद्रूपं सिद्धं भवति इत्यर्थः सम्यक् पुष्प्यति अस्तु ततः अग्रे एषः इदानीम् उदाहरणेषु प्रविष्टः क्रमशः इदानीम् उदाहरणानि साधनीयानि वर्तन्ते आदौ साध्वर्थे तदनन्तरं पुष्प्यदर्थे तदनन्तरं पच्यमानार्थे सर्वादौ साध्वर्थे उदाहरणम् अस्माभिः इदानीम् अवलोक्यते तत्र उक्तं मूले किं हेमन्ते साधुः हैमनः प्रावारः इति प्रथमम् उदाहरणं तर्हि तत्र पश्यन्तु
कथं विग्रहः? हेमन्ते साधुः इति विग्रहः कर्तव्यः। सम्यक्। ततः किं कर्तव्यं? हेमन्त ङि इति सप्तम्यन्तात् कालात् साधुपुष्प्यपच्यमानेषु इति अर्थे गम्यमाने कालवाचकः हेमन्तशब्दः वर्तते। साध्वर्थे तत्र साधुः इत्यस्मिन् अर्थे च प्रकृते सर्वत्राणचतलोपश्च कथयति पश्यन्तु व्याख्याता। सर्वत्राणचतलोपश्च पूर्वं सूत्रं पठितमस्ति अस्माभिः। इत्यणि तलोपः नाम एतेन अणप्रत्ययः भवति, तक्त इत्यस्य च लोपः भवति। सम्यक्। का स्थितिः? हेमन्त अ त इत्यस्य लोपः हेमन् अ एवं किल? ततः आदिवृद्धिः हैमन् अ हैमन इति भवति। सुप्रत्ययः सस्यऋत्वे विसर्गे सति हैमनः इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः अग्रिमे अर्थे नाम पुष्प्यदर्थे उदाहरणम् अधुना अस्माभिः वर्तते द्रष्टव्यं। तद्भवति एवं पश्यन्तु। मूले वसन्ते पुष्प्यन्ति वासन्त्यः कुन्दलताः इति। तत्र रूपं वस्तुतः अस्माभिः साधनीयमत्र वासन्त्यः इति। एवं खलु? अर्थः कः? तत्र पुष्प्यदर्थः वर्तते, अतः एव विग्रहः कृतः। वसन्ते पुष्प्यन्ति इति, पुष्पविकसने इति अस्ति खलु, नाम विकसन्ति इत्यर्थः। वसन्ते पुष्प्यन्ति वासन्त्यः कुन्दलताः इति। समीचीनं। तर्हि वासन्त्यः इति रूपं साधनीयं। तच्च कथम् इति चेत् वसन्ते पुष्प्यन्ति इति विग्रहः अत्र कार्यः। समीचीनं। ततः परं वसन्ति इति सप्तम्यन्तात् कालात् साधुपुष्प्यपच्यमानेषु इत्यस्मिन् अर्थे गम्यमाने सन्धिवेलाद्युरुतुनक्षत्रेभ्योऽण् इत्यनेन सूत्रेण प्रकृते अण् इति प्रत्ययः विधेयः। समीचीनम्। अतः वसन्त क्षन्तव्यः, आं सत्यं, तत्र वसन्त अ इति खलु। वसन्त आदिवृद्धिः, अण् इति अणित् अस्ति, अतः तद्धितेषु चामादेतेन आदिवृद्धिः वासन्त। सम्यक्। तत्र कथयति व्याख्याता। पश्यन्तु। टिड्ढाणै इति ङीप्। टिड्ढाणै द्वयसजदग्नै मात्रे दग्नै मात्र तयप् ठक्टं कं कोरपः इत्यनेन सूत्रेण ङीप् प्रत्ययः। वासन्त ई भत्वात् अलोपः वासन्त् ई वासन्ती सुप्रत्ययः हल्ङ्यादिना सोर्लोपः एकवचने वासन्ती इति भवति। बहुवचने तु वासन्त्यः इति भवति। त्रिकोऽर्थः उदाहरणस्य आहत्य नाम वसन्ते विकसन्ति, वसन्तकाले विकसन्ति इमाः कुन्दलताः इति। कुन्दलता नाम लताविशेषः भवति कुन्दलता। ताः इमाः कुन्दलताः वासन्त्यः कुन्दलताः वर्तन्ते। अतः समीचीनम्। ततः अन्तिमः अर्थः पच्यमानार्थः। पुष्प्यदर्थः तु पठितः, पच्यमानार्थः अधुना पठ्यते। तत्र पच्यमानार्थेषु उदाह्रियते। मूले पश्यन्तु। पच्यमानार्थे उदाहरणं तत्र प्रदीयते। किं पश्यन्तु। शरदि पच्यन्ते शारदाः शालयः इति। नाम शरदर्तौ याः शालयः पच्यन्ते, ये शालयः, शालिशब्दः पुल्लिङ्गे प्रायः इति स्मरामि, तथापि सकृत् भ्रमवारणाय कोशं पश्यामि। शालिः सत्यं पुल्लिङ्गे, अतः पुल्लिङ्गे इदम् उदाहरणं। शरदि पच्यन्ते शारदाः शालयः इति। शालिः शाली शालयः एवं रूपाणि। अस्तु।
नाम धान्यविशेषः भवति खलु, तण्डुलविशेषः लभ्यते यस्मात् सः शालिः। अस्तु, तर्हि प्रकृते शरदि पच्यन्ते इति विग्रहे सति शरद् ङि इति सप्तम्यन्तात् कालात् साधु पुष्प्यत्पच्यमानेषु इत्यस्मिन् अर्थे, नाम पच्यमानार्थे सन्धिवेलाद् ऋतुनक्षत्रेभ्योण इत्यनेन सूत्रेण तत्र अण् इति प्रत्ययः विधीयते। अतः तत्र शरद् अण् आदिवृद्धि शारद् अ शारदा इति भवति। सुप्रत्ययः सस्य ऋत्वे विसर्गे सति शारदाः इति बहुवचने। समीचीनम्। अतः शारदाः, एते शारदाः शालयः सन्ति इति अर्थः तत्र अस्य उदाहरणस्य अवगतः भवति। एवञ्च त्रिषु अर्थेषु तत्र साधुः, तत्र पुष्प्यत्, तत्र पच्यमानम् इत्यादिषु त्रिष्वपि अर्थेषु अस्माभिः तत्र एकमेकम् उदाहरणं दृष्टम्। इतः परम् अस्मिन् सूत्रे तु एतावानेव विशेषः अस्ति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रिमं च सूत्रं भवति एवम्: उप्ते च इति। तत्र उप्ते इति प्रथमाविभक्तेः सप्तमीविभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र व्याख्याता तत्र किं किम् अनुवर्तते इति आदौ द्रष्टव्यं। तदेव व्याख्याता कथयति तत्र इत्येव, नाम तत्र जातः इत्यस्मात् तत्र इति अनुवर्तते इत्यर्थः। सम्यक्। कालात् साधु पुष्प्यत्पच्यमानेषु इत्यस्मात् सूत्रात् कालात् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे इत्यादिकमपि सर्वम् अत्र अनुवर्तते। सम्यक्। ततः प्रकृते सूत्रार्थः कर्तव्यः। मूले तावत् सूत्रार्थः नोक्तः, उदाहरणमेव उक्तं। व्याख्यात्रा सूत्रार्थः उच्यमानः वर्तते। किं कथयति? कालवाचिनः सप्तम्यन्तात्, नाम कालवाचकः शब्दः अपेक्षितः, स च सप्तम्यन्तः अपेक्षितः उक्ते अर्थे यथा विहितं प्रत्ययाः स्युः इति। अर्थः कथयति उप्यन्ते इति। मूले उदाहरणं दत्तं खलु, हेमन्ते उप्यन्ते हैमन्ताः यवाः इति। कोऽर्थः उप्यन्ते? कः तत्र धातुः? तद् कथयति व्याख्याता। डुवपबीजसन्ताने इति। बीजसन्ताने डुवप्, तस्य वप् इति अवशिष्यते। तत्र सम्प्रसारणादिकं कृत्वा कर्मणि उप्यते, उप्येते, उप्यन्ते एवं रीत्या रूपाणि भवन्ति। अन्यथा वपति इति परस्मैपदे भवति रूपं। कथयति डुवपबीजसन्ताने भूतकालस्त्वविवक्षित इति भावः इति। प्रकृते अस्तु, अस्याः पङ्क्तेः समन्वयनं पश्चात् करिष्यामः। आदौ उदाहरणं यद् मूले दत्तं, किं हेमन्ते उप्यन्ते हैमन्ताः यवाः इति। तर्हि तत्र हेमन्त इत्यस्मात् शब्दात् प्रकृतसूत्रेण उक्ते च इत्यनेन सूत्रेण नाम अस्मिन् अर्थे सन्धिवेलादृतनक्षत्रेभ्योण इत्यनेन सूत्रेण नक्षत्रवाचकात् हेमन्तशब्दात् अणप्रत्ययः भवति। आदिवृद्धौ हैमन्त् हैमन्त सुप्रत्ययः सस्य ऋत्वे विसर्गे सति हैमन्तः इति रूपं सिद्धं भवति। समीचीनम्। प्रकृते व्याख्याता कथयति डुवपबीजसन्ताने इति उक्त्वा कथयति नाम उप्यन्ते इत्यत्र कः धातुः इति आदौ कथयति। ततः परम् अस्माभिः अर्धविरामः अथवा पूर्णविरामः व्याख्यायाम् अवगन्तव्यः, यदि नास्ति तर्हि। ततः कथयति भूतकालस्त्वविवक्षित इति भावः। नाम प्रकृते उदाहरणे वर्तमानकालस्य काले एव उदाहरणं विवक्षितं। हेमन्ते उप्यन्ते ते हैमन्ताः यवाः इति, न तु हेमन्ते उप्ताः इति।
यद्यपि उक्ते च उक्ते तर्हि इत्यत्र यः क्तप्रत्ययः सः क्तप्रत्ययः भूतार्थे क्तप्रत्ययः अस्ति इति न इति कथयन्नस्ति उदाहरणस्य प्रतिपादनेन। अपि च व्याख्यात्रापि तदेव उच्यमानं वर्तते। तदेव कथयति तत्त्वबोधिनीकारः अत्र कथयति सूत्रे भूतकालः अतन्त्रमिति भावः। नाम भूतकालार्थे एव वस्तुतः क्तप्रत्ययः सः, परन्तु सः कालार्थः प्रयुक्तः क्तप्रत्ययः अथवा भूतकालः अतन्त्रं नाम अप्रधानः वर्तते। तत्र भूतकालार्थकः क्तप्रत्ययः प्रयुक्तः स्यान्नाम तथापि तेन तत्र सः अप्राधान्यमेव भजते, तत्र वर्तमानत्वमेव विवक्षितम् अस्ति। अत्र एतादृशसिद्धान्तकथने भाष्यं तु एकवारं द्रष्टव्यम्। अतः एव तत्र एतादृशम् उदाहरणं मूलकारेण प्रदत्तं वर्तते। भवतु नाम इति एतावान् विशेषः एतत् सूत्रगतः भवति। आश्वयुज्यावुञ् इति सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैक्षिकप्रकरणस्यास्य अस्माकं क्रमे 21 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।